नमं भगवत्महारुद्राय नमं नमामि समीशाननिर्वाणरूपं विभुं व्यापकं ब्रह्मवेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवाचं भजेहं निराकारोंकारमूलं तुर्यं गिराज्ञानगुतं संगिरिशां करालं महाकालकालं कृपालं गुणागार संचार पारं नतोऽहं साराश्रीशङ्काशगौरं गम्भीरं मनोद्भूतकोटिप्रभाश्रीशरीरं स्फुरणमौलिकल्लोलिनी चारुगङ्गालसदालवालेन्दुकण्ठे भुजङ्गा चलत्कुण्डलपुरुषनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालं मृगादिचर्मां भ्रमुण्डमालं प्रियं शङ्करं सर्वनाथं भजामि। प्रचण्डं प्रकृष्टं प्रगल्भं परेशम् अखण्डमजं भानुकोटिप्रकाशं त्रयः शूलनिर्मूलनं शूलपाणिं भजेऽहं भवानी प्रतिभावगम्याम्। कलायितकल्याणकल्पान्तकारि सदा सज्जनानन्दाता पुरारि चिदानन्दसङ्गोह महापहारि प्रसिद्ध प्रसिद्ध प्रभो मन्मथारि न यावतु मानाथ पादारविन्दं भजन्ति ह लोके परिवानराणं न तावत् सुखं सङ्गं तापनाथं प्रसिद्धं प्रसर्भूतादिवासात्। न जानामि योगं जपं नैव पूजां न तु अहं सदा सर्वदा सम्भुतुभ्यं जराजन्मदुघोगतातप्यमानं प्रभो पाहि अपर्णमामि शम्भो नमामि शम्भो प्रभो पाहि अपर्णमामि शम्भो। नमः शिवाय स्वप्नेश्वरदेव महारुद्राय रुद्राचकमिदं पृक्त्वा विप्रेमिणं हरतु सहि। जे पतन्ति निराभक्त्या तेषां सम्भं प्रसिद्ध्यति, जे पठन्ति निराभक्त्यां तेषां सम्भं प्रसिद्ध्यति। हे अकर्म कर्मदायक हे कालो कालो महाकालो महामृत्युञ्जय साम्ब सदा शंकर स्वप्नेश्वर महाप्रभु जजमान मान कर उत्तरोत्तर उन्नति कर प्रभु समस्त व्याधि भय उपद्रव निवारण समस्त विघ्न विघ्नमस्तु भोलानंद एक बार हरि बोल जय शंकर बम बोल महादेव की जय, जय बाबा स्वप्नेश्वर महादेव शंभो। हर।